आयंगोपस्त्रक्रमेन्मादम्बणः तद्रजप्तिर्वाः मोत्तपेभ्यो एकेभ्यः यन्द्रक्षदभ्यः जदाभया गुरुग्रहस्य मद्भाग कर्माकारमण्डलः आउटनामहल्यं स्थापयामः कर्ममण्डलं यद्वेदमर्यामस्य तमहेभ्ययायदाः अजयत्वयोः अनुष्ठे शत्रक्षत्रशत्रमयधः शत्रुनिर्भरहन्ता शत्रचन्द्राभिपुनेयुष्पा महादेवानां पदवे कविनां भूप्राणां हेमराणाः स्वनार्धाणाः विष्णुराणाः सोमपवित्रमत्यत्रयभन्ना देवाभ्यः सुरभ्यः ओम मकिर्भजदामावास्यामे आमयामि पूजयामि ओम गोरद्धाय ओम नमोवामहेदनेभ्यः वीडियो सिनेमा अक्षर नवी అత్త సినిమా నవ్వట్లేదు ఏంటి కొట్టావేంటి ఏరా పండు ఒక్క ఫోటో అన్నా తీసేవా అంటావు రేపు బాబు 3 రోజులు ఉంటాం మనం ఆంటీ నువ్వు ఒకసారి తిరిగితే ఆపేస్తా వీడియో.